श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 46 सर्गः। गतेषु वानरेन्द्रेषु रामः सुग्रीवमब्रवीत् कथं भवान् विजानीते सर्वं वै मण्डलं भुवः। सुग्रीवश्च ततो रामम् उवाच प्रणतात्मवान् श्रूयतां सर्वमाख्यास्ये विस्तरेण वचो मम। यदा तु दुन्दुभिं नाम दानवं महिषाकृतिं प्रतिकालयते वाली मलयं प्रति पर्वतम् तदा विवेश महिषः मलयस्य गुहां प्रति विवेश वाली तत्रापि मलयं तज्जिघांसया। ततोऽहं तत्र निक्षिप्तः गुहाद्वारि विनीतवत् न च निष्क्रामते वाली तदा संवत्सरे गते। ततः क्षतजवेगेन आपुपूरे तदा बिलम् तदहं विस्मितो दृष्ट्वा भ्रातुः शोकविशार्दितः। अथाहं गतबुद्धिस्तु सुव्यक्तं निहतो गुरुः शिलापर्वतसङ्काशा बिलद्वारि मया कृता अशक्नुवन्निष्क्रमितुं महिषो विनशिष्यति। ततोऽहमागां किष्किन्धां निराशस्तस्य जीविते राज्यञ्च सुमहत्प्राप्य ताराञ्च रुमया सह मित्रैश्च सहितस्तस्य वसामि विगतज्वरः। आजगाम ततो वाली हत्वा तं वानरर्षभः ततोऽहमददां राज्यं गौरवाद्भययन्त्रितः। समां जिघांसुर्दुष्टात्मा वाली प्रव्यथितेन्द्रियः परिकालयते क्रोधात् धावन्तं सचिवैः सह। ततोऽहं वालिना तेन सोऽनुबद्धः प्रधावितः नदीश्च विविधाः पश्यन् वनानि नगराणि च आदर्शतलसङ्काशा ततो वै पृथिवी मया अलातचक्रप्रतिमा दृष्टा गोष्पदवत्कृता। पूर्वां दिशं ततो गत्वा पश्यामि विविधान् द्रुमान् पर्वतान् सदरीन् रम्यान् सरांसि विविधानि च। उदयं तत्र पश्यामि पर्वतं धातुमण्डितं क्षीरोदं सागरं चैव नित्यमप्सरसालयम्। परिकालयमानस्तु वालिनाभिद्रुतो ह्यहं पुनरावृत्य सहसा प्रस्थितोऽहं तदा विभो। दिशस्तस्यास्ततो भूयः प्रस्थितो दक्षिणां दिशं विन्ध्यपादपसङ्कीर्णां चन्दनद्रुमशोभिताम्। द्रुमशैलान्तरे पश्यन्
भूयो दक्षिणतो पराम् अपराम् च दिशम् प्राप्तः वालिना समभिद्रुतः स पश्यन् विविधान् देशान् अस्तम् च गिरिसत्तमम् प्राप्य चास्तम् गिरिश्रेष्ठम् उत्तरम् सम्प्रधावितः हिमवन्तम् च मेरुम् च समुद्रम् च तथोत्तरम् यदा न विन्दे शरणम् वालिना समभिद्रुतः तदा माम् बुद्धिसम्पन्नः हनुमान् वाक्यमब्रवीत् इदानीं मे स्मृतं राजन् यथा वाली हरीश्वरः मतङ्गेन तदा शप्तः ह्यस्मिन्नाश्रममण्डले प्रविशेद्यदि वा वाली मूर्धास्य शतधा भवेत् तत्र वासः सुखोऽस्माकम् निरुद्विग्नो भविष्यति तत्र पर्वतमासाद्य ऋष्यमूकम् नृपात्मजा न विवेश तदा वाली मतङ्गस्य भयात्तदा एवं मया तदा राजन् प्रत्यक्षमुपलक्षितम् पृथिवीमण्डलम् सर्वम् गुहामस्म्यागतस्ततः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 46 सर्गः।